पुण्डरीकस्वमायाध्वर्वाम् यो मर्त्यस्य मनसो जवीयान्द्रिबन्धुरो वृषणावातरम्भाः त्रिबन्धुरेण त्रिवृतारथेन त्रिचक्रेण सुहृदायातमर्वात् जिन्वतं गाजिन्वतमर्वतो नो बद्ध्वयतमश्विना वीरमस्मे प्रवद्यामना सुहृदारथेन दस्राविमं शृणुतं शोकमद्रेः किमङ्गवां प्रत्यवर्तिं गमिष्ठापुर्विप्रासो अश्विना पुराजाः आवांशेनासो अश्विना वहन्तु रथे युक्ता स आशवः पतङ्गाः ये अप्तुरो दिव्यासो न गृध्रा अभिप्रयो नासत्या वहन्ति आवां रथं युवतिस्तिष्ठदत्र जुष्वी नरादुदिता सूर्यस्य परिवामश्वा वपुषः पतङ्गावयो वहन्त्वरुषा अभीते उद्वन्दनमैरतं दंसना आभिरुद्रेभं दस्रा वृषणाशचीभिः निष्टौव्यं पारयतः समुद्रात् पुनश्च वानं चक्रतुर्युवानम् युवमत्र एव नीताय तप्तमूर्जमो मानमश्विनावधत्तम् युवं कण्वायापि रिक्ताय चक्षुः प्रत्यधत्तं सुष्टुतिं जुजुषाणा युवं धेनुं शयवेनाधितायापिन्वतमश्विना पूज्याय अमुञ्चतं वर्तिकामं हसो निप्रतिजङ्घां विष्पलाया अधत्तम् युवं श्वेतं प्रेतव इन्द्रजूतमहिहनमश्विना दत्तमश्वम् जोहूत्रमर्यो अभिभूतिमुग्रं सहस्रसां वृषणं वीर्भङ्गम् तावां नरा स्ववसे सुजाता हवामहे अश्विना नाधमानाः आन उपवसुमता रथेन गिरो जुषाणा सुभिताय यातम् आश्येनस्य जवसा नूतनेनास्मेयातं नासत्या सजोषाः हरेरिवामश्विना रातहौ यशश्वत्तमाया उषसो व्युष्टौ हरिः ॐ हरिः ॐ कारा आधद्धोत्रा आश्विना वां को वाञ्चोष उभयोः तथा विधात्य प्रचेताः विद्वांसा विद्दुरः पृच्छेद विद्वानिच्छा परो अचेताः नो चिन्नुमर्ते अक्रौ ता विद्वांसा आहवामहे वां ता नो विद्वांसा मन्मवोचेतमद्य प्राचर्दयमानो युवाकोः विपृच्छामि पाक्यान देवान् वषट्कृतस्याद्भुतस्य दस्रा भातं च सह्यसो युवं च रभ्यसो नः प्रयाघोषे भृगवाणेन शोभेयया आवाचा यजति पज्रियो वा आम् प्रैषर्युर्न विद्वान् श्रुतं गा आयत्रं तकवानस्याहं चिद्भिरिरेभा आश्विना वाम् आक्षीषुभस्पतिदन् युवं ह्यास्तं महोरन् युवं वायन्निरततं सतम् तानो वसु सुगोपास्यातं पातं नो वृकादघायोः मा कस्मै धातमभ्यमित्रिणे नो मा कुत्रा नो गृहेभ्यो धेनवो गुः स्तनाभुजो अशिश्वेः गृहीयन्मित्रधितये युवाकुराये च नो मिमीतं वाचवत्यै ईशे च नो मिमितं धेनुमत्यै अश्विनो रसनं रथमनश्वं वाजिनी एवतोः
तेनाहं भूरि चाकन अयं समहमातनूह्याते जना अनु सोमपेयं सुखोरथाः अधः स्वप्नस्य निर्विदे भुञ्जतश्च रेवताः उभातावसृनश्यतः हरिः ॐ हरिः ॐ अश्विनावेह गच्छतं नासत्यामा विवेनतम् हंसाविव पततमासुता उप अश्विना हरिणा विव गौराविवानुयवसम् हंसाविव पततमासुता उप अश्विना वाजिनीव सोजुषेथाम्यग्नभिष्टये हंसाविव पततमासुता उप अत्रेर्यद्वामवरोहन् रुहि समजो हवीनाथमाने वयोषा शेनस्य चिज्जवसा नूतनेनागच्छतमश्विना शन्तमेन विजिहेष्वनस्पतेयो निःशोष्यन्त्या इव श्रुतं मे अश्विना हवं सप्तवध्रिं च मुञ्चतम् गीतायनाथमानाय ऋषये सप्तवध्रये मायाभिरश्विना युवं वृक्षं सञ्च विचाचतः यथा वातः पुष्करिणीं समिङ्गयति सर्वताः एवा ते गर्भये जतु निरैतु दशमास्यः यथा वातो यथा वनं यथा समुद्र एजति एवा त्वं दशमास्य सहावे जरायुणा दशमासाञ्च शयानः कुमारो अधिमातरि निरैतु जीवो अक्षतो जीवो जीवन्त्या अधि हरिः ॐ हरिः ॐ आशुभ्रायातमश्विना स्वश्वागिरो दस्राजुजुषाणा युवाको हव्यानि च प्रतिभृता वीतं नाह प्रवामन्धा आंसि मद्यान्यस्तुररं गन्तं हविषो वीतये मे तिरो अय्यो हवनानि श्रुतं नाह प्रवां रथो मनो जवा इयर्ति तिरोरजांस्यश्विना शतोतिः अस्मभ्यं सूर्यावसो इयानः अयं हयद्वा देवयाहु अद्रिरूर्ध्वो विभक्ति सोमसुद्युवभ्याम् आवल्गो विप्रो ववृतेत हव्यैः चित्रं हयद्वां भोजनं न्वस्तिन्यत्र ये महिष्वन्तं युयोतम् यो वा आमोमानं दधते प्रियः सन् उतत्यद्वा आञ्जुरते अश्विना भूच्य वा आनाय प्रतीत्यं हविर्दे अधियद्वर्प इतौ ओतिधत्तः उतत्यं भुज्युमश्विना सखा आयो मध्ये जहुर्दुरे वा आसः समुद्रे निरीं वर्षदरा वायो युवाकोः वृका आय चिज्ज समानाय शक्तमुत श्रुतं शयवे भूयमाना यावज्ञामपिन्वतमपो न स्थर्यं चिच्छक्यश्विनाशतेभिः एषस्य कारुज्जरते सूक्तैरग्रे बुधान उषसा सुमन्वा ईशातं वर्धदज्ञापयो अभिर्यूयं पात स्वस्तिभिः सदा नः हरिः ॐ हरिः ॐ आविश्ववाराश्विना गतं न प्रतथसा नमवाचि वां पृथिव्याम् अश्वो न वाजीषु न पृष्ठो अस्तादायस्तेन ध्रुवसेन योनिम् तिशक्ति सा वा सुमतिश्च निष्ठाता अपि घर्मो मनुषो दुरोणे यो वा समुद्रान् सरितः पिबर्ते तग्वा छिन्न सुयुजा आयुजानः यानि स्थानान्यश्विना ददाथे दिवो यक्विषोषधीषु भिक्षु निपर्वतस्य मूर्धनि सदन्तेषं जना आयदाशुषे वहन्ता
शनिष्ठम् देवा ओषधीष्वप्सु यद्योग्या अश्नवैथे ऋषीणा पुरो निरत्नादथतौन्या अस्मे अनुपूर्वाणि चक्यतुर्युगानि शुश्रुवांसा आदिदश्विना पुरोण्यभिब्रह्माणि चक्षाथे ऋषीणा प्रतिप्रयातम् वरमाजनायास्मे वामस्तु सुमतिर्निष्ठा यो वाञ्जग्नो नासत्या हविष्मा कृतब्रह्मा समर्यो भवाति उपप्रयातम् वरमावसिष्ठमिमा ब्रह्माण्डुच्यन्ते युवभ्याम् इयम् मनीषा इयमश्विना गिरिमां सुवृत्तिम् वृषणाजुषेथा इमा ब्रह्माणि युवयून्यग्मन् यूयम् पात स्वस्तिभिः सदा नः हरिः ओम् हरिः ओम् अपस्वसुरुषसो नग्जिहीते ऋणक्ति कृष्णीररुषाय पन्थाम् अश्वा गोमघावाम् हुवे मदिवानक्तम् शरुमस्मद्युयोतम् उपायातम् दाशुषे मत्या आयरथेन वाममश्विना वहन्ता युयुतमस्मदनिराममीवाम् दिवानक्तम् माद्वीत्रासीथाम्नः आवाम्रतमवमस्याम् व्युष्टौ सुम्नाय वो वृषणो वर्तयन्तु स्यूमगभस्तिमृतयुग्भिरश्वैराश्विना वसुमन्तम् वहेथाम् यो वाम्रथो नृपति अस्ति वोढा त्रिबन्धुरो वसुमा उस्रयामा आनयेनाना सत्योपयातमभियद्वाम् विश्वप्स्न्यो जिगाति युवम् च वानम् जरसो मुमुक्तम् निपेदव ऊहतुराशुमश्वम् निरंहसस्तमसस्पर्तमत्रिम् निजाहुषम् शिथिरेधातमन्तः इयम् मनीषा इयमश्विना गिरिमां सुवृत्तिम् वृषणाजुषेथा इमा ब्रह्माणि वायुन्यग्मन् यूयम् पात स्वस्तिभिः सदा नः हरिः ओम् हरिः ओम् आगोमताना सत्यारथेनाश्वा आवता पुरुश्चन्द्रेण यातम् अभिवाम् विश्वा नियुतः सचन्ते स्पार्हया श्रिया तन्वा शुभाना आनो देवेभिरुपयातमर्वाक् सजोषसाना सत्यारथेन युवोधिनः सख्या पित्र्याणि समानो बन्धुरुततस्य वित्तम् उदुस्तोमा आसो अश्विनो ओरपुरुषञ्जामि ब्रह्माण्युषतश्च देवीः आविवा आसन्नोदसीधिष्ठे मे अच्छा विप्रो नासत्या विभक्ति विषेदुच्छन्त्यश्विना उषासः प्रभाम् ब्रह्माणि कारवो भरन्ते ऊर्ध्वम् भानुम् सविता देवो अश्वेदघृतग्नयः समिधा आचरन्ते आपश्चात्ता सत्या पुरस्तादाश्विनायातमधरादुदग्धात् विश्वतः पाञ्चजन्येन राया यूयम् पात स्वस्तिभिः सदा नः हरिः ओम् हरिः ओम् अरिष्मतमसस्पारमस्य प्रतिस्तोमम् देवयन्तो दधानाः पुरुदं सा पुरुतमा पुराजामत्याहवते अश्विनागीः न्युप्रियो मनुषः सादिहोता सत्यायो यजते वन्दते च अश्नीतम् मध्वो अश्विना उपाक आवा आम्बोचे विदथे एषु प्रयस्वान्
अहेम यज्ञम् पथामुराणा इमां सुवृत्तिम् वृषणाजुषेथाम् सृष्टिवेव प्रेषितो वामबोधिप्रतिस्तो मयिजरमाणो वसिष्ठः उपत्यावह्निगमतो विषम् नो रक्षोहणा संभृता वीलुपाणि समन्धांस्यग्मतमत्सराणि मानो मर्धिष्टमागतम् शिवेन पश्चाता सत्या पुरस्तादाश्विनायातमधरादुदत्तात् विश्वतः पाञ्चजन्येन राया यूयम् पात स्वस्तिभिः सदा नः हरिः ओम् हरिः ओम् दूरादिहेव यत्सत्यरुणः विभानुम् विश्वधातनत् नृवद्दस्रामनो युजारथेन पृथुपाजसा स चेथे अश्विनोषसम् युवाभ्याम् वाजिनीवसो प्रतिस्तोमा अदृक्षत वाचम् दूतो यथो हिषे पुरुप्रियाण ऊतये पुरुमन्द्रा पुरोवसो सुषे कण्वा आसो अश्विना मंहिष्ठा वाजसा तमेषयन्ता शुभस्पति गन्ता आरादाशुषो गृहम् तासु देवाय दाशुषे सुमेधामवितारिणी धृतैर्गव्योतिमुक्षतम् आनस्तोममुपद्रवत्तूयम् शेनेभिराशुभिः यातमश्वेभिरश्विना येभिस्तिस्रः परावतो दिवो विश्वानिरोचना त्रीन् रक्तून् परिदीयथः उत नो गोमतीरिष उत सातिरहर्विदा द्विपथः सातये एसितम् नो गोमनन्दमश्विना सुवीरम् सुरथम् रयिम् वोढमश्वा आवतीरिषाः वावृधाना शुभस्पति दस्रा हिरण्यवर्तनी पिबतम् सौम्यम् मधु अस्मभ्यम् वाजिनीवसो मघवद्भ्यश्च सप्रथाः छर्दिर्यन्तमदाभ्यम् निशुभ्रम् हजनानाम् याविष्टम् तु यमागतम् मोष्वा अन्या उपारतम् अस्य पिबतमश्विना युवम् मदस्य चारुणः मध्वो रातस्य धिष्ण्या अस्मे आवहतम् रयिम् शतवन्तम् सहस्रिणम् पुरुक्षुम् विश्वधायसम् पुरुत्राचिद्विवा नरा विह्वयन्ते मनीषिणाः वागद्भिरश्विना गतम् जना आसो वृत्तबर्हिषो हविष्मन्तो अलङ्कृताः युवाम् भवन्ते अश्विना अस्माकमद्य वा आमयम् सोमो वाहिष्ठो अन्तमः युवाभ्याम् भूत्वश्विना यो ह वा मधुनो धृतिराहितो रथचर्षणे ततः पिबतमश्विना तेन नो वाजिनीवसोपश्वे तोकायशङ्गवे वहतम् पीवरीरिषाः उत नो दिव्या इष उत सिन्धोरहर्विदा अपद्वारे एव वर्षतः कदा वा आन्तव्यो विधत्समुद्रे जहितो नरा यद्वा रथो विभिष्पतात् युवम् कण्वा आयना सत्यापि रिप्ताय हर्म्ये शश्वदूतीर्दशस्यथः ताभिराया आतमोतिभिर्नव्यसेभिः सुशतिभिः यद्वा वृषण्वसु भुवे यथा आचित्कण्वमावतम् प्रियमेधमुपस्तुतम् अत्रिम् शिञ्जारमश्विना यथोतकृत्वेधनेम् शुङ्गोष्वगस्यम् यथा वाजे एषु सोभरिम् एतावद्वा वृषण्वसो अतो भाभूयो अश्विना गृणन्तः सुम्नमीमहे रथम् हिरण्यबन्धुरम् हिरण्याभीषुमश्विना आहिस्थातो दिविस्पृशम् हिरण्यये एवाम्रभिरीषा अक्षो हिरण्ययाः उभा चक्रा हिरण्यया
तेन नो वाजिनीवसु परावतश्चिदागतम् कूपे मां सुष्टुतिम् मम आवहेथे पराकात् पूर्वेरश्नन्ता आवश्विना ईशो दासीरमत्या आनो अद्युम्नैराश्रवो अभिरारायाया आतमश्विना पुरुश्चन्द्राना सत्या देहवा आङ्कृषितप्सवो वयो वहन्तु पर्णिनाः अच्छा अस्वध्वरम् जनम् रथम् वामनुगाय संययिषा वर्तते सः न चक्रमभिवाधते हिरण्ययेन रथेन द्रवत्पानिभिरश्वैः बीजवनाना सत्या युवम् मृगम् जागृवाम् संस्वदतो वा वृषण्वसु तानः पृङ्क्तमिषारयिम् तामे अश्विना सनीनाम् विद्याधनवानाम् हरिः ओम् हरिः ओम् उलीराथामृतायते युञ्जाथा आमश्विना रथम् अन्तिषद्भूतो वामवाः निमिषश्चज्रवीयसारथेनाया आतमश्विना अन्तिषद्भूतो वामवाः उपस्तृणीतमत्र ये हिमेन घर्ममश्विना अन्तिषद्भूतो वामवाः कुहस्तः कुह जग्मतुः कुहश्येनेव पेततुः अन्तिषद्भूतो वामवाः यदद्य कर्हि कर्हि शुश्रूयातमिमम् हवम् अन्तिषद्भूतो वामवाः अश्विना आयामभूतमानेदिष्टम् याम्याप्यम् अन्तिषद्भूतो वामवाः अवन्तमत्र ये गृहम् कृणुतम् युगमश्विना अन्तिषद्भूतो वामवाः वरे एथे अग्निमातपो वदते वल्वत्रये अन्तिषद्भूतो वामवाः प्रसप्तवद्भिराशसाधारा आमग्नेरशायत अन्तिषद्भूतो वामवाः इहागतम् वृषण्वसु शृणुतम् म इमम् हवम् अन्तिषद्भूतो वामवाः किमिदम् वा पुराणवज्जरतोरिवशस्यते अन्तिषद्भूतो वामवाः समानम् वा सजात्यम् समानो बन्धुरश्विना अन्तिषद्भूतो वामवाः यो वाम्रजांश्विना रथो वियातिरोदसी अन्तिषद्भूतो वामवाः आनो गव्येभिरश्वैः सहस्रैरुपगच्छतम् अन्तिषद्भूतो वामवाः मानो गव्येभिरश्वैः सहस्रेभिरतिख्यतम् अन्तिषद्भूतो वामवाः अरुणप्सुरुषा अभूतकज्योतिर्रतावरी अन्तिषद्भूतो वामवाः अश्विनासु विचाकषद्वृक्षम् परशुमा इव अन्तिषद्भूतो वामवाः पुरम् न धृष्णवारुज कृष्णया आबाधितो विषा अन्तिषद्भूतो वामवाः हरिः ओम् हरिः ओम् आमेहवम् न सत्याश्विना गच्छतम् युवम् मध्वः सोमस्य पीतये इमम् मे स्तोममश्विनेमम् मे शृणुतम् हवम् मध्वः सोमस्य पीतये अयम् वाम् कृष्णो अश्विना हवते वाजिनीवसु मध्वः सोमस्य पीतये शृणुतम् चरितुर्हवम् कृष्णस्य स्तुवतो नरा मध्वः सोमस्य पीतये छर्दिर्यन्तमदाभ्यम् विप्राय स्तुवते नरा मध्वः सोमस्य पीतये गच्छतम् दाशुषो गृहमित्था स्तुवतो अश्विना मध्वः सोमस्य पीतये युञ्जाथाम्रासभम् रथे विध्वङ्गे वृषण्वसो मध्वः सोमस्य पीतये
त्रिबन्धुरेण त्रिवृता रथेनायातमश्विना मध्वः सोमस्य पीतये नो मे गिरो न सत्याश्विना प्रावतं युवम् मध्वः सोमस्य पीतये हरिः ॐ हरिः ॐ उभाहि दस्राभिषजामयो भुवो भादक्षस्य वचसो बभूवथोः ता वां विश्वको हवते तनु कृते मानो वियौ उष्टं सख्या मुमोचतम् कथा नूनं वां विमना उपस्तवद्युवं धियं ददतुर्वस्य इष्टये ता वां विश्वको हवते तनु कृते मानो वियौ उष्टं सख्या मुमोचतम् युवं हिष्मा पुरुभुजे ममे धतुं विष्णाप्ये ददतुर्वस्य इष्टये ता वां विश्वको हवते तनु कृते मानो वियौ उष्टं सख्या मुमोचतम् उतत्यं वीरं धनसामृजेषिणं दूरे चित्सन्तमवसे हवामहे यस्य स्वाधिष्ठा सुमतिः पितुर्यथा मानो वियौ उष्टं सख्या मुमोचतम् ऋतेन देवः सविता शमायत ऋतस्य शृङ्गमुर्विया विपप्रथे घृतं सा आसाहमहि चित्कृतन्यतो मानो वियौ उष्टं सख्या मुमोचतम् हरिः ॐ हरिः ॐ उभा नूनं तदिदर्थयेथे वितन्वाते धियो वस्त्रापसे एव सध्रीचीनायातवे प्रेमजीगः सुदिने एव पृक्ष आतं सयेथे पुष्टारे एव पर्वरे शुश्रयेथे प्रायोगे वश्वाद्राशासुरेथाः दूते बहिष्ठो यशसा जने एषु मापस्थातमहिषेवा आवपानात् साकं युजा शकुनस्य एव पक्षा अश्वेव चित्राय जुरागमिष्टम् अग्निरिव देवयोधि दिवांसा परिज्मानेव यजतः पुरुत्रा आपीवो अस्मे पितरे एव पुत्रो देवरुचा नृपति इव तुर्यै ईर्येव पुष्यै किरणे एव भुज्यै सृष्टिवाने एव हवमागमिष्टम् वंसगेव पूषर्या शिम्बाता मित्रे वरुता शतरा शातपन्ता वाजे एवोच्चा वयसा घर्मेष्ठा मेषे एषा सपर्या पुरी ईशा शृण्ये एव जध्वरी तुर्धरी नैतोषेव दुर्धरी पर्धरीका उदन्यजे भजे मनामधेरु तामे जराय वजरं मरायु वज्रेव चर्चरं जारं मरायु शर्धे वार्थे एषु तर्तरीत उग्रा युघोनापत्खरमज्राखरज्रुत् वायुर्न पर्धरक्षयद्रयीणाम् घर्मेव मधुजठरे सनेरु भगे एविता तुर्फरी भारिवारम् पतरेव चचरा चन्द्रनिर्णिम् मनरङ्गा मनन्या न जग्मी गृहन्ते एव गम्भरे एषु प्रतिष्ठा पादे एव गाधं तरते विदाथः कर्णे एव शासुरनुहि स्मरार्थो वंशे एव नो भजतं चित्रमप्नाः आरङ्गरेव मद्वेरयेथे सारघेव गविनीचीनवारे कीनारे एव स्वेदमाशिष्विदाना श्यामे एवोजासूयवसात् सचेते हृद्यामस्तोमं सनुयामवाज मानो मन्त्रं सुरथे होपयातम् यशो न पक्वं मधुगोष्वन्तरा भूतांशो अश्विनो काममप्राह हरिः ॐ हरिः ॐ यथा सोमः प्रातः सवने अश्विनोर्भवति प्रियः यथा सोमः प्रातः सवने अश्विनोर्भवति प्रियः
एवामे अश्विनावर्च आत्मनिद्रियताम् एवामे अश्विनावर्च आत्मनिध्रियताम् यथा मधु मधुकृतः संभरन्ति मधावधि यथा मधु मधुकृतः संभरन्ति मधावधि एवामे अश्विनावर्च आत्मनिद्रियताम् एवामे अश्विनावर्च आत्मनिध्रियताम् यथा मक्षा इदम् मधु न्यञ्जन्ति मधावधि यथा मक्षा इदम् मधु न्यञ्जन्ति मधावधि एवामे अश्विनावर्चस्तेजो बलमोजश्च ध्रियताम् एवामे अश्विनावर्चस्तेजो बलमोजश्च ध्रियताम् अश्विना सारघेण मा मधुनान्तम् शुभस्पति अश्विना सारघेण मा मधुनान्तम् शुभस्पति यथा वर्चस्वतीम् वाचमावदानि च नागो अनु यथा वर्चस्वतीम् वाचमावदानि जनागो अनु हरिः ओम् हरिः ओम् गर्भम् धेहि सिनीवालि गर्भम् धेहि सरस्वति गर्भम् ते अश्विनौ देवावाधत्ताम् पुष्करस्रजा गर्भम् धेहि सिनीवालि गर्भम् धेहि सरस्वति गर्भम् ते अश्विनौ देवावाधत्ताम् पुष्करस्रजा गर्भम् धेहि सिनीवालि गर्भम् धेहि सरस्वति गर्भम् ते अश्विनौ देवावाधत्ताम् पुष्करस्रजा गर्भम् धेहि सिनीवालि गर्भम् धेहि सरस्वति गर्भम् ते अश्विनौ देवावाधत्ताम् पुष्करस्रजा हरिः ओम् अश्विना भगः स्वस्ति देव्यदिति न नर्वणाः स्वस्ति पूषा असुरो दधातु नः स्वस्ति द्यावा पृथिवी सुचेतुनाः स्वस्तये वायुमुपब्रवामहे सोमम् स्वस्ति भुवनस्य यस्पतिः बृहस्पतिम् सर्वगणम् स्वस्तये स्वस्तय आदित्यासो भवन्तु नः विश्वे देवानो अद्य स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये देवा अवन्तृभव स्वस्तये स्वस्ति नो रुद्रः पातुम् हसः स्वस्ति मित्रा वरुणा स्वस्ति पथ्ये रेवति स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदिते कृधि स्वस्ति पन्थामनुचरेम सूर्या चन्द्रमसा आविव पुनर्ददाघ्नता जानता सङ्गमेमहि स्वस्त्ययनम् तार्षमरिष्टनेमिम् महद्भूतम् वायसम् देवतानाम् असुरग्नमिन्द्रसकम् समर्चो बृहद्यशो नावमिवारुहेम अम्भोमुचमाङ्गिरसम् गयम् च स्वस्त्या आत्रेयम् मनसा च ताक्ष्यम् प्रलयतपाणिः शरणम् प्रपद्ये स्वस्ति संवादेष्वभयम् नो अस्तु प्रलयतपाणिः शरणम् प्रपद्ये स्वस्ति संवादेष्वभयम् नो अस्तु प्रयतपाणिः शरणम् प्रपद्ये स्वस्ति संवादेष्वभयम् नो अस्तु ॐ शान्तिः शान्तिः शान्तिः